त्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तत् एकवारं स्मरामः। गतदिवसे तत्र तत्पुरुषस्याङ्गुरेः संख्याव्ययादेः इति सः तु विगतपाठे तत्सूत्रं तु विगतपाठे पठितं ह्यः अहस्सर्वैकदेशसंख्यातपुण्याच्चरात्रेः इति सूत्रमेकं पठितं। तत्र अहर्ग्रहणं द्वन्द्वार्थम् इति वार्तिकं पठितम् अहर्ग्रहणसन्दर्भे। अपि च अहस्सर्वैकदेशसंख्यात इत्यादि सूत्रस्य सर्वाणि उदाहरणानि क्रमशः दृष्टानि। ततः परं राजाः सखिभ्यश्टच् इति सूत्रम् आरब्धं पठितं, तस्य उदाहरणानि दृष्टानि। तत्र आदौ राजन् अन्तस्य तत्पुरुषस्य अपि च सख्यन्तस्य तत्पुरुषस्य टच् सहितस्य उदाहरणद्वयं दृष्टम्। राजन्नन्तस्य तु उदाहरणद्वयं, पुल्लिङ्गे परमराजः, स्त्रीलिङ्गे अतिराजी इति। सख्यन्तस्य कृष्णसखः इति टजन्तम् उदाहरणं दृष्टम्। ततः अहन् शब्दविषये तु अस्ति कश्चन विशेषः इति कृत्वा अह्नष्टखोरेव इति तत्र टिलोपसन्दर्भे कश्चन विशेषः वर्तते। नाम अहन् शब्दस्य टिलोपः चेत् कर्तव्यः तर्हि टखोः परतोः एव सः टिलोपः भवति इति नियमार्थं, नाम नस्तद्धिते इत्यनेन एव सिद्धे नियमार्थमिदं सूत्रम् आरब्धम्। तत्र उदाहरणद्वयं क्रमशः दृष्टम्। टचि उत्तमाहः इति, खे प्रत्यये परतश्च ज्यहीनः द्यहीनः इति च उदाहरणं, ज्यहीनः क्रतुः इति च उदाहरणं दृष्टम्। तत्र कश्चन विचारः अवशिष्टः अस्ति। ज्यहीनः क्रतुः इति तु सिद्धम्। ततः परं व्याख्यात्रा कञ्चन विचारम् उपस्थाप्य ततः परं मूले लिङ्गविशिष्टपरिभाषायाः अनित्यत्वात् मद्रराज्ञी इत्येव प्रयोगः भवति, मद्रराजी इति प्रयोगः न भवति इति इत्यस्मिन् विषये चर्चा करिष्यते। व्याख्यायाम् अधुना प्रविशामः। खे उदाहरति द्वे अहनि भृत इति अत्यन्तसंयोगे द्वितीया भृतः परिक्रीतः इत्यर्थः। ज्वहीनः इत्यत्र प्रक्रियां दर्शयति, तद्धितार्थे द्विगुरिति। कोत्र तद्धितः इत्यत आह तमधीष्टे भृतो भूतो भावी इति। तथा च द्विहन् शब्दात् खस्य ईनादेशे अन्नष्टखोरेव इति टिलोपे द्व्यहीनः इति रूपम् इत्यर्थः। एतत् सर्वम् अस्माभिः गतपाठे विचारितम्। तत्र कथयति अग्रे, नन्वत्र अह्नो न एतेभ्यः इति अह्नादेशः कुतः न स्यात्, क्व ज्वहीनः इत्यत्र अह्नादेशः कुतः न भवति? अह्नादेशप्रवृत्तिः भवितुम् अर्हति खलु। यतः अह्नो न एतेभ्यः इत्यनेन किमुच्यते? नाम
तत्र सर्वादिभ्यः परस्य अहन् शब्दस्य अह्नादेशः स्यात् समासान्ते परे इति पठिष्यते। अचिरेण एव तत्सूत्रम् अस्माभिः पठिष्यते। तर्हि तेन प्रकृते अह्नादेशः कुतः न भवति? अग्रे कथयति, न च खे नाम ख प्रत्यये परतः टीलोपविधि सामर्थ्यात् न अह्नादेशः इति वाच्यम्। नाम खे प्रत्यये परतः अह्नष्टखोरेव इत्यस्य सूत्रस्य टीलोपविधायक सूत्रस्य सामर्थ्यवशात् तत्र न अह्नादेशः नाम अह्नादेशः न भवति इत्यपि न वक्तव्यम्। नाम एवमपि वक्तुं न शक्यते। कुतः? अहीन इत्यत्र खे टिलोपविधेः चरितार्थत्वात्। नाम अहीन इत्यादयः प्रयोगाः भवन्ति। अहं शब्दात् ख प्रत्ययपरतः अहीन इति रूपं निर्मीयते। तत्र टिलोपविधेः चरितार्थत्वम् अस्ति एव खलु। अतः प्रकृते टिलोपविधि सामर्थ्यात् अन्नादेशः न भवति इति यत् समाधानमुच्यते तन्न युज्यते इति चेत् न इति कथ्यते। इति चेत् न, कुतः न? समासान्ते परे एव अह्नादेशविधानात् तत्सूत्रं पठिष्यते, परन्तु सूत्रस्य अर्थः अवलोक्यताम्। किं कथयति? सर्वादिभ्यः परस्य अहन् शब्दस्य अह्नादेशः स्यात्। नाम अह्नोह्न एतेभ्यः इत्यनेन सूत्रेण अह्नादेशः यदि कर्तव्यः तर्हि समासान्तप्रत्ययः अपेक्षितः। परे समासान्तप्रत्ययस्य आवश्यकता वर्तते। प्रकृते अत्र अवधानं कुर्वन्तु। नाम कस्य उदाहरणस्य विषये इदमुच्यते? जहीनः इति उदाहरणस्य विषये उच्यते। प्रकृते तु समासान्तप्रत्ययः एव नास्ति खलु। प्रकृते तु कः प्रत्ययः विहितः? ख प्रत्ययः विहितः। केन विहितः? रात्र्यः संवत्सराच्च इत्यनेन विहितः। तत्र द्विगोर्वा इत्यस्य अनुवर्तनं भवति इति मूले अनुपदमेव उक्तम्। तच्च तमधीष्टो भृतो भूतो भावी इत्यस्मिन् अधिकारे भवति इत्यपि उक्तम्। तत्र अवधानेन पश्यन्तु, रात्र्यः संवत्सराच्च इति खप्रत्ययविधायकं यत् सूत्रम् तत्सूत्रम् पञ्चमाध्यायस्य प्रथमपादस्य 87तमं सूत्रं वर्तते। समासान्ताः इत्यधिकारः क्व आरब्धः? स तु पञ्चमाध्यायस्य 4थे पादे 68तमं सूत्रं वर्तते। तत्र समासान्ताः इत्यधिकारः आरब्धः वर्तते। तर्हि समासान्तेषु एव नान्तर्भवति एषः। कः? ख। अह्नोह्न एतेभ्यः इत्यस्मै सूत्राय तु नाम अहन् शब्दस्य अह्नादेशाय समासान्तप्रत्ययः कश्चन अपेक्षितः परे। तदैव सः अह्नादेशं कर्तुं शक्नोति। प्रकृते तु ख प्रत्ययः अस्ति। स च प्रत्ययः स च प्रत्ययः समासान्ताः इत्यस्य अधिकारे नान्तर्भवति। तदेव एवम् उक्त्वा नाम समासान्ते परे एव अह्नादेशविधानात् एवम् उक्त्वा अग्रे कथयति, प्रकृते तु समासान्तविधेः अनित्यत्वात् राजाः सखिभ्यश्टच इति न टच। नाम अत्र तु प्रकृते टच नास्ति। नाम समासान्त तर्हि टच कुतः न? नाम ख प्रत्ययः विहितः। ख प्रत्ययः तु विशेषविधिसामर्थ्यात् विहितः। तत्र तद्धितेषु ख प्रत्ययस्य अस्याम् अवस्थायां प्रवृत्तिः अस्ति। द्विगोर्वा इत्यादि अनुवृत्तिवशात् तत्सर्वं कथं ख प्रत्ययः प्राप्नोति इति मूले एव उक्तम्। अस्माभिः च उदाहरणस्य सिद्धिवेदायां विस्तरेण सः विषयः स्पष्टीकृतः। तर्हि टच कुतो न? केन? राजाः सखिभ्यश्टच अहन्नन्तत्वम् अस्ति एव खलु। इति टच कुतः न? इति तत्र उच्यते समासान्तविधेः अनित्यत्वात्। नाम समासान्तविधयः अपि प्रयोगानुसारं प्रवर्तन्ते।
लक्ष्यानुसारं प्रवर्तन्ते, नित्यतया एव प्रवर्तन्ते इति नास्ति। अतः समासान्तविधेः च अनित्यत्वं कथं तत्तु सर्वम् अस्माभिः तद् नाम नित्यता कथं भवति, नित्यत्वस्य कश्चन प्रकारः अस्माभिः पूर्वमपि पठितः। सामान्येन नाम नित्यशास्त्रं किं भवति तदपेक्षया यदवशिष्टं तस्य अनित्यत्वमेव भवति। तुदति इत्यादि प्रयोगवेलायां तत्र पूर्वपरनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इत्यत्र, परन्तु क्वचित् कस्यचित् वैयर्थ्यं विज्ञाप्यापि अनित्यत्वम् अथवा नित्यत्वम् आविष्क्रियते। समासान्तानाम् अनित्यत्वं कथम् इति विषयः अग्रे स्पष्टीभविष्यति। सद्यः एषः सिद्धान्तः अस्माभिः मनसि स्थापनीयः यत् समासान्तविधयः ये भवन्ति, समासान्तविधयः नाम समासान्तप्रत्ययाः ये सन्ति ते नित्यतया एव प्रवर्तन्ते इति नास्ति। तर्हि द्व्यहन् इति शब्दादपि टचाभाव्यमेव इति नास्ति। कुतः? समासान्तविधेः अनित्यत्वात्। प्रकृते विशिष्टा व्यवस्था अपि उक्ता वर्तते। अतः विशिष्ट व्यवस्था सामर्थ्यात् प्रकृते ख इति प्रत्ययः अपि संगतः, ख इति प्रत्ययः तत्र भवति, स च न समासान्तः। टचस्तु प्रकृते अनित्यत्वात् न प्रवृत्तिः, एवं रीत्या अवगन्तव्यम्। अग्रे पुनः कथयति, यद्यपि उत्तमाः इत्यत्र द्व्यहीन इत्यत्र च नस्तद्धिते इत्येव टिलोपः सिद्धः, एवं किल? तथापि आह्निकम् इत्यादौ आवश्यकस्य नियमविधेः विधिमुखेनापि प्रवृत्त्यभ्युपगमात् तदिह प्रवृत्तेः अभ्युपगमात् इह उपन्यासः खलु। नाम उभयत्रापि उत्तमाः द्व्यहीन इत्यत्र यः टिलोपः अस्ति सः नस्तद्धिते इत्यनेन सिद्ध्यति एव खलु। परन्तु तथापि अस्माभिः नियमः पूर्वं कृतः एव खलु। नाम टचि खेच परे एव अहन् शब्दस्य टिलोपः भवतु। तत्कार्यं नस्तद्धिते इत्यनेनापि सिद्धं, किञ्च अस्माभिः नाम अन्यस्मिन् प्रत्यये परतः अहन् शब्दस्य न लोपः, तेः लोपः न भवतु। एतदर्थमपि अन्नष्टखोरेव इति अस्ति इति पूर्वम् उक्तमेव, प्रत्युदाहरणं मूले एव चर्चितमासीत्। टखोरेव किं, टखोरेवेति किम्, अह्ना निवृत्तम् आह्निकम्, कालाठै इत्यधिकारे तेन निवृत्तम् इति ठै, टिलोपाभावादल्लोपः इत्यादि प्रत्युदाहरणं पूर्वं चिन्तितम्। तर्हि प्रकृतेऽपि टिलोपः नस्तद्धिते इत्यनेन यद्यपि भवितुम् अर्हति, परन्तु आह्निकम् इत्यादौ आवश्यकत्वं वर्तते। नाम आह्निकम् इत्यादौ आवश्यकस्य नियमविधेः विधिमुखेन अपि, नाम प्रकृते नस्तद्धिते इत्यनेन सिद्ध्यति सत्यं, परन्तु आह्निकम् इत्यादौ न सिद्ध्यति। तत्र नाम आह्निकम् इत्यादावपि टिलोपः यथा न स्यात् तदर्थम् अयं नियमः वर्तते। अन्यथा नस्तद्धिते इत्यनेन एव, नाम अस्य सूत्रस्य यदि प्रवृत्तिमेव न कुर्मः, अस्य नियमस्य यदि उद्भावमेव न कुर्मः, तर्हि आह्निक इत्यादावपि तत्र टिलोपप्रसक्तिः स्यात्। सा तु टिलोपविधिः, नाम सः टिलोपविधिः आह्निकम् इत्यत्र न प्रवर्तेत। तद् अस्माभिः गतपाठे प्रत्युदाहरणचिन्तनसमये, नाम व्याख्यात्र एव प्रत्युदाहरणं यद् दत्तं प्रवर्तते तत्र प्रत्युदाहरणसन्दर्भे विस्तरेण चर्चितं वर्तते। अतः प्रकृते नियमविधित्वात् अस्य सूत्रस्य उपन्यासः अपेक्षितः। यद्यपि सत्यं नस्तद्धिते इत्यनेनैव सिद्ध्यति इत्युक्त्वा, इदानीं
अन्तिमः यः विचारः अवशिष्टः अस्ति सूत्रे तं विचारम् आरभते। तस्य अवतरणिकां कथयति। किम्? ननु मद्राणां राज्ञी मद्रराज्ञी इत्यत्रापि लिङ्गविशिष्टपरिभाषया राजाः सखिभ्यश्टच् इति टच् स्यात्। एवं किल? मद्रराज्ञी इति अस्ति कश्चन प्रयोगः। तत्र च परिभाषा अस्माभिः पठिता एव। शब्दाधिकारप्रकरणादारभ्य तां परिभाषां शृण्वन्तः स्मः। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति। तर्हि प्रकृते मद्रराज्ञी इत्यत्रापि तत् स्यात्। मद्रराजन् इत्यत्र स्त्रीत्वविवक्षायां टच् प्रत्ययः स्यात्, परन्तु सः टच् नापेक्षितः। यतः टच् यदि स्यात् तर्हि मद्रराज्ञी इत्यस्य सिद्धिः न स्यात्, मद्रराजी इत्येव स्यात्। तत् कथं स्यात् तत्सर्वं चिन्तयामः। कथयति राजाः सखिभ्यश्टच् इति टच् स्यात् इति आशङ्क्याः किमाः? लिङ्गेति अनित्यत्वादिति। नाम लिङ्गविशिष्टपरिभाषायाः अनित्यत्वान्नेह नाम अत्र न भवति। अत्र नाम क्व? मद्रराज्ञी इत्यत्र न भवति। किं न भवति? नाम टच् न भवति इति कथयति अग्रे। समासान्तप्रकरणे लिङ्गविशिष्टपरिभाषा नेति ज्ञाप्रातिपदिकात् इत्यत्र भाष्ये उक्तत्वादिति भावः। समासान्तानां सन्दर्भे लिङ्गविशिष्टपरिभाषा न प्रवर्तते, भाष्यं तत्र प्रमाणम् अस्ति इत्यर्थः। तच्च प्रमाणं ज्ञाप्रातिपदिकात् इति सूत्रे अन्वेष्टव्यं, तत्र उक्तम् अस्ति ऋषिणा। कुतः न प्रवर्तते? तत्र कारणानि सन्ति एव। लक्ष्यस्य सिद्ध्यर्थमेव खलु व्याकरणम्। अतः लक्ष्यस्य सिद्ध्यर्थम एव तस्य नित्यत्वं, नाम लक्ष्यमादाय एव नित्यत्वम् अनित्यत्वम् अथवा प्रवृत्तिः अप्रवृत्तिः वा ज्ञातव्या। एतादृश अनित्यविधानानाम्। अग्रे कथयति मद्रराज्ञीति न च टचि सत्यपि। न टच् यदि क्रियते तथापि यस्येति च इति ईकार लोपे मद्रराज्ञ शब्दात्, नाम टच् भवतु नाम टच् प्राप्नोतु नाम, तर्हि टचि सति मद्रराज्ञी इति शब्दः खलु। मद्रराज्ञी टच्, मद्रराज्ञी टच् इत्यवस्थायाम् इकारलोपः क्रियते। का स्थितिः? मद्रराज्ञ इति शब्दात् टित्वात् ङीपि, पुनः टित्वात् ङी प्रत्ययं विधाय मद्रराज्ञी इति निर्बाधं खलु। मद्रराज्ञी इति सिद्ध्यति एव खलु। तर्हि एवमपि वक्तुं न शक्यते इति कथयति। कुतः न शक्यते इति चेत् टचिः सति, नाम टच् यदि क्रियेत तर्हि भस्याढे तद्धिते इति पुंवत्वे, नाम यदि टच् प्रकृते क्रियेत तर्हि भस्याढे तद्धिते इत्यनेन वार्तिकेन पुनः पुंवत्वं स्यात्। नाम मद्रराज्ञी इत्यस्य पुंवत्वेन मद्रराजन् इत्येव श्रूयेत, मद्रराज इत्येव श्रूयेत। तस्य च मूलप्रातिपदिकत्वेन मद्रराजन् इति श्रूयेत। तेन किं? पुंवत्वे टिलोपे, ततः टिलोपः स्यात्, अन् इति भागस्य लोपः स्यात्, मद्रराज इत्येव स्यात्। ततः तत्र मद्रराजी इत्येव प्रयोगः स्यात्। अतः प्रकृते टच् न कर्तव्यः एव, सति टचि एव सर्वापि अव्यवस्था अस्ति।
यतः मद्रराज्ञी इत्यस्य तु रूपसिद्धिः टचं विना अपि सम्भवत्येव खलु। मद्रराजन् ञीप् इति स्त्रीत्वविवक्षायां ञीप् इति भवति। ततः परं वयम् अल्लोपोनः इत्यनेन तत्र जकारोत्तरवर्ति यः अकारः अस्ति तस्य लोपं कुर्मः। मद्रराज न इ, ततः परं स्तोश्चुनाश्चुः इत्यनेन नकारः ञत्वं प्राप्नोति, ञकार ञ इति वर्णः तस्य स्थाने आगच्छति। अतः मद्रराज ञ इ, मद्रराज्ञी इति प्रयोगः सिद्धः भवति। परन्तु यदि टच् स्यात्, नाम लिङ्गविशिष्टपरिभाषया मद्रराज्ञी इति शब्दादपि टच् यदि स्यात् तर्हि पुनः भस्याढेतद्धिते इत्यनेन सूत्रेण तस्य पुंस्त्वं प्राप्नोति। सतिर्पुंस्त्वे पुनः तत्र टिलोप प्रसंगे सति मद्रराज इत्यस्मात् शब्दात् तर्हि नीपि सति मद्रराजी इति अनिष्टः प्रयोगः स्यात्। स तु नापेक्षितः इति कृत्वा एव तत्र लिङ्गविशिष्टपरिभाषायाः अनित्यत्वमेव स्वीकर्तव्यम्। तर्हि लिङ्गविशिष्टपरिभाषायाः स्वीकारे प्रकृते सूत्रे, नाम राजाः सखिभ्यश्चित्यत्र सूत्रे राजन् इति शब्दः यः स्वीकृतः तस्य राजन् इति प्रातिपदिकं यत् स्वीकृतं तत्प्रातिपदिकग्रहणे तस्य लिङ्गविशिष्टस्यापि ग्रहणं प्रकृते न भवति। कुतः? समासान्तप्रसङ्गः वर्तते। समासान्तप्रसङ्गे सत्यपि कुतः? समासान्तप्रसङ्गे अस्याः परिभाषायाः अनित्यत्वात्। तर्हि अनित्यत्वात् स्त्रीलिङ्गसन्दर्भे अयं टच् न प्रवर्तते इत्यर्थः। तथा चेत् इदानीं शङ्का स्यात् बुद्धौ, नाम पूर्वं परमराजः अतिराजी इति उदाहरणद्वयं कथं निर्मितम्? अतिराजी इति खलु उदाहरणं साधितम्। अतिराजी इत्यत्रापि नीपा एव, नाम टजन्तत्वात् तस्य टिदन्तत्वं स्वीकृत्य नीपा अतिराजी इति रूपं साधितम्। तत् कथम् इति चेत् तत्र लिङ्गविशिष्टपरिभाषा प्रवर्तते इत्यर्थः। लक्ष्यानुसारम् अतएव तस्य अनित्यत्वं नाम क्वचित् प्रवर्तते क्वचित् न प्रवर्तते, क्वचिदेव तस्य प्रवृत्तिः भवति। यत्र लक्ष्यम् अपेक्ष्येत तत्रैव प्रवृत्तिः, यत्र लक्ष्यं नापेक्ष्यते तत्र प्रवृत्तिः न इत्यर्थः। एवञ्च एतावान् विचारः अस्मिन् सूत्रे भवति अन्नष्टखोरेव इत्यत्र। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं च सूत्रं वर्तते अह्नो न एतेभ्यः इति। तत्र अह्नः इति प्रथमं पदं वर्तते, षष्ठीविभक्तेः एकवचनान्तं तत्पदं वर्तते। द्वितीयम् अस्ति अह्न इति पदं, तत् विधीयमानं प्रथमान्तम् अस्ति अकारान्तं पदं, यथा रामः तद्वत् अह्नः इति। पूर्वं तु प्रथमं पदं तु अह्नः इति, अहन् इति नकारान्तस्य षष्ठ्यन्तं पदं, समीचीनं। द्वितीयं पदम् अह्नः इति, अह्न इति अकारान्तस्य प्रथमान्तं पदम् इति विशेषेण अत्र अवधानं कर्तव्यम्। एतेभ्यः, एतद् इति शब्दस्य तत्र पञ्चमी विभक्तेः बहुवचने एतेभ्यः इति भवति इत्यर्थः। एवं तर्हि सूत्रस्य पदच्छेदः दृष्टः। तत्र इदानीम् अर्थकरणे प्रवेष्टव्यं वर्तते। तत्र एतत् शब्देन के ग्राह्याः बहुवचने प्रयुक्तं वर्तते। स पञ्चमी विभक्तेः बहुवचनम् अस्ति। एतेभ्यः, एतेभ्यः नाम केभ्यः कथयति व्याख्याता। पूर्वसूत्रे
अहः सर्वैकदेशसङ्ख्यातपुण्यशब्दाः निर्दिष्टाः। तत्र चकारेण संख्याव्यये अनुकृष्टे। कुतः? संख्याव्यय तत्पुरुषस्याङ्गुले संख्याव्ययादेः एवं किल। अहः शब्दवर्जन् ते सर्वे एतत् शब्देन परामृश्यन्ते इति किल। तत् अहः शब्दः प्रकृते नायाति, अन्ये तु सर्वेपि एतत् शब्देन परामृश्यन्ते। तर्हि एतत् शब्देन तेषां सर्वेषाम् अपि अत्र ग्रहणं कर्तव्यम्। केषां? सर्वैकदेशसङ्ख्यातपुण्य इत्येतेषां, तत्र च संख्याव्यये इत्येतेषां च। न तु अहः शब्दः, नाम अहः शब्दः तु प्रकृते नायाति। कुतः? अहः शब्दात् परस्य अहन् शब्दस्य तत्पुरुषे असम्भवात् इति। नाम अस्माभिः एतेन सूत्रेण किं कर्तव्यं वर्तते? अनेन सूत्रेण अहन् शब्दस्य, अहन् इति नकारान्तस्य शब्दस्य स्थाने अह्न इति अकारान्तः आदेशः कर्तव्यः वर्तते। परन्तु कदा? यदा अयम् अहन् इति शब्दः एतेभ्यः परे भवति। केभ्यः परे भवति इति चेत् सर्वैकदेशसङ्ख्यातपुण्य संख्या अव्ययेभ्यः इत्येतेभ्यः परे यदा अहन् इति शब्दः भवति तदा। पश्यन्तु, 88तमं सूत्रमिदं भवति किल। अपि च 86तमं सूत्रं भवति संख्याव्ययादेः, तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः इति। 87तमं सूत्रं भवति अहस्सर्वैकदेशसङ्ख्यातपुण्याच्चरात्रेः। 88तमं सूत्रं भवति अह्नोन्न एतेभ्यः इति। अतः अष्टाध्याय्याः सूत्रक्रमबुद्धिम् अत्र विशेषेण कुर्वन्तु। कदाचित् अत्र एतादृशी शङ्का अपि जायेत, राजाः सखिभ्यश्च च इत्यतः राजाः राजा सखी एतेषामपि अनुवर्तनं कुतः न इति चेत् अष्टाध्याय्यां तत्सूत्रं तु अग्रे अस्ति। क्व? अस्मादपि सूत्रात् अग्रे अस्ति। का तस्य संख्या? 91तमं तत्सूत्रं वर्तते। अतः तस्य सम्बन्धः अत्र नास्ति। अष्टाध्याय्याः क्रमं बुद्धौ संस्थाप्य प्रकृते गतसूत्रद्वयात् तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः इत्यस्मात् संख्याव्ययादेः, अपि च अहस्सर्वैकदेशसङ्ख्यातपुण्याच्चरात्रेः इत्यस्मात् सर्वैकदेशसङ्ख्यातपुण्यशब्दानाम् अनुवर्तनं भवति। तत्र अहः शब्दस्य तु प्रकृते एतत् शब्देन परामर्शः न भवति। कुतः न भवति इति चेत् तत्र कारणं कथयन्नस्ति अधुना व्याख्याता। नाम अहः शब्दात् परस्य अहन् शब्दस्य तत्पुरुषे असम्भवात्। नाम तत्पुरुषसमासे क्वापि तादृशः प्रयोगः न दृश्यते यत्र पूर्वपदं कर्मधारी एव, षष्ठी तत्पुरुषे वा अथवा अन्यस्मिन् कस्मिंश्चिदपि तत्पुरुषस्य भेदे वा, यस्मिन् अहन् शब्दात् नाम पूर्वपदम् अहन् भवेत्, उत्तरपदमपि अहन् एव भवेत्। तादृशः यः कोऽपि प्रयोगः तत्पुरुषे न सिद्ध्यति। अतः असम्भवादेव तत्र अहन् शब्दः प्रकृते एतत् शब्देन न परामृश्यते। एतत् शब्देन प्रकृते सर्व एकदेश संख्यात पुण्य संख्या अव्ययम् एते षट् विषयाः एव परामृश्यन्ते। षट् शब्दाः एव परामृश्यन्ते, न तु अहन् इत्यपि परामृश्यते इत्यर्थः। अस्तु, एतावतीं स्पष्टतां विधाय एतावन्तम् अभिप्रायं मनसि कृत्य सूत्रार्थं कथयति। किं? सर्वादिभ्य इति समासान्ते परे इति। पश्यन्तु, सूत्रार्थम् अधुना पश्यामः। सर्वादिभ्यः परस्य,
सर्वादिभ्यः के कथं लभ्यन्ते एतत् शब्दात् एतत् शब्देन परामृश्यन्ते तदस्माभिः ज्ञातमेव। तेभ्यः परस्य नाम क्रमशः एतेभ्यः एतेषु कश्चन शब्दः तस्मात् परः यः अहं शब्दः अहं शब्दस्य अह्नादेशः भवति। नाम अह्न इति अकारान्तः आदेशः भवति। कदा? समासान्ते परे। नाम समासान्तः प्रत्ययः परे अपेक्षितः किल? अपि च तत्पुरुषः अपि अन्तर्भवति। तत्पुरुषस्य इत्यस्यापि प्रकृते अनुवर्तनम् अस्ति। अतः तत्पुरुषस्य अत एव उक्तं खलु तत्र व्याख्याता स्पष्टीकृतः खलु विषयः। अहः शब्दात् परस्य अहं शब्दस्य तत्पुरुषे असम्भवात्। नाम तत्पुरुषे एव अयं प्रसङ्गः युज्यते। कुतः? तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः ततः तत्पुरुषस्य इत्यस्य अनुवर्तनं प्रकृते आयाति। अतः अस्तु तर्हि सूत्रार्थेन एतावता सूत्रेण एतावता ज्ञातं सर्वादिभ्यः परः यः अहं शब्दः तत्पुरुषस्थः तस्य अहं शब्दस्य स्थाने अह्न इति अकारान्तः आदेशः भवति इति। भवतु तत्र उदाहरणं निर्वास्यते। सर्वाण्णः सर्वपूर्वम् अहं शब्दस्य उदाहरणं सर्वाण्णः। पूर्वपूर्वस्य पूर्वाण्णः एकैकस्यापि उदाहरणं वयं द्रक्ष्यामः। तत्र णत्वम् अपेक्षितम् अस्ति। सर्वशब्दात् परः अहं शब्दः तस्य स्थाने अह्न इति आदेशं वयं करिष्यामः। तत्र णत्वं कर्तव्यं वर्तते। अस्माभिः तावत् ये ये विधयः एतावत्पर्यन्तं णत्वसम्बद्धाः पठिताः तैः विधिभिः प्रकृते णत्वं न सम्भवति इति कृत्वा णत्वप्रकरणस्य अष्टमाध्यायस्य अन्यं कञ्चन विधिं प्रकृते उपस्थापयति। सूत्रम् अस्ति अह्नोदन्तात् इति। तत्र सूत्रे पदद्वयं वर्तते। अह्नः इति षष्ठीविभक्तेः एकवचनं वर्तते। अहन् इति शब्दस्य अदन्तात् इति च अत् अन्ते यस्य तद् अदन्तं तत्र पंचमी विभक्तेः एकवचनं वर्तते। प्रकृते षष्ठी अह्नः अह्नोदन्तात् इत्यत्र षष्ठी स्वीकर्तव्या वा प्रथमा स्वीकर्तव्या वा इति एकक्षणं किञ्चित् अह्नोदन्तात् प्रथमान्तम् इदं पदं वर्तते। यतः आदेशः खलु एषः। सत्यं सत्यम्। अतः प्रथमान्तम् इदं पदम् अह्नः नैव आदेशः नास्ति। आदेशस्तु अस्माभिः अह्नोह्न एतेभ्यः इत्यनेन खलु विधीयते। तत्र प्रथमान्तम् अस्ति द्वितीयं पदम् अह्नः इति। तर्हि नाम अह्न इति यः आदेशः तस्य तत्र विद्यमानः यः नकारः तस्य णत्वं भवति इति सूत्रार्थः ज्ञातव्यः। परन्तु षष्ठ्यन्ततया स्वीकर्तव्यं वा प्रथमान्ततया स्वीकर्तव्यं वा इति अस्ति विचारणीयम्। षष्ठ्यन्तं स्वीकृतं वर्तते।
अन्येन टीकाकर्त्रा। षष्ठ्यन्तमेव अस्ति। अस्तु, समग्रं पठित्वा विषयः स्पष्टः भविष्यति। व्याख्याता किं कथयति तदेकवारं पश्यामः। सद्यः षष्ठ्यन्तम् अस्ति इति पदं, नाम अत्र पूर्वपदम् अह्नः इति षष्ठ्यन्तम् अस्ति इति बुद्धौ स्थापयामः। कश्चन परिष्कारः अत्र यदि अपेक्षितः स्यात् पश्यामः। अस्तु, सूत्रार्थकरणेनापि निर्णयः भविष्यति, षष्ठ्यन्तं वा प्रथमान्तं वा इति। आम्, व्याख्यात्रा किं कथ्यमानमस्ति इति चेत् पूर्वपदात् संज्ञायामगः इत्यतः पूर्वपदात् इत्यनुवृत्तम् अदन्तात् इत्यत्र अन्वेति। पूर्वपदात् इत्यस्य अनुवर्तनम् अस्ति। अग्रे कथयति रसाभ्यां नोणः समानपदे इति सूत्रं षकारवर्जम् अनुवर्तते। रसाभ्यां तत्र रसाभ्याम् इति न वक्तव्यं, परन्तु रेफात् नाम रसाभ्याम् इत्यत्र तत्र षकारस्यापि अंशः अन्तर्भवति, सः नानुवर्तते, रेफांशः एव ततः अनुवर्तते। रेफांशः अवशिष्टञ्च सूत्रम्, नाम रेफात् नोणः समानपदे इति ततः अनुवर्तते इत्यर्थः। पूर्वपदात् इत्यनेन पूर्वपदस्थात् इति विवक्षितम्। पूर्वपदे तिष्ठति पूर्वपदस्थम्। तदाह अदन्तपूर्वेति। अधुना सूत्रार्थं पश्यामः। किम्? अदन्तपूर्वपदस्थात् नाम पूर्वपदं कीदृशमपेक्षितम्? अकारान्तम् अपेक्षितम्, यस्य अन्ते अकारः स्यात्। तादृशात् पूर्वपदस्थात् रेफात् परस्य नाम पूर्वपदे पूर्वपदस्य अदन्तत्वम् अपेक्षितं, तस्मिंश्च रेफः अपेक्षितः, यः निमित्तभूतः भवति नकारस्य णत्वं कर्तुं। त्रिषु वर्णेषु अन्यतमः त्रयः वर्णः र ष ऋ, तेषु त्रिषु रेफः निमित्तभूतः भवति। अतः रेफात् परस्य अह्नादेशस्य नाम अह्नादेशः यः कृतः वर्तते, कस्य स्थाने? अहन् इत्यस्य स्थाने अह्न इति यः आदेशः कृतः वर्तते, तस्य नस्य णः स्यात्, तस्य नकारस्य णः भवति इति। तर्हि एतावता सूत्रं विज्ञाय सूत्रार्थं दृष्ट्वा अह्नः इति पदं कस्यां विभक्तौ स्यात् इति निर्णयः अस्माभिः कर्तव्यः वर्तते। नाम प्रकृते आदेशः परिगणितः वर्तते, नाम अहन् शब्दस्य यः आदेशः विधीयते, केन? गतसूत्रं यत् पठितम्, अह्नो न एतेभ्यः इत्यनेन। तर्हि आदेशः यदि ग्राह्यः तर्हि प्रकृते प्रथमा स्वीकर्तव्या, सा च प्रथमा षष्ठ्यर्थे भवति इत्यपि वक्तुं शक्नुमः। तत्र वस्तुतः अग्रे अपि महान् विचारः प्रवर्त्स्यति। प्रथमान्तं यदि स्वीकृतं तर्हि तत्र षष्ठ्यर्थे प्रथमा स्वीकर्तव्या। नाम अह्नः इति यः अहन् शब्दस्य स्थाने अह्न इति यः आदेशः अकारान्तः कृतः वर्तते, तस्य यः नकारः तस्य ण इति भवति इत्यर्थः। यदि तु अह्नः इत्यत्र साक्षात् षष्ठी एव स्वीकृता, तर्हि तु अहन् शब्दस्य अह्नादेशः यः कृतः इति दीर्घाध्याहारः कर्तव्यः स्यात्। अतः प्रथमा एव युज्यते इति मम भाति। अतः एव सूत्रार्थः अपि तथा लभ्यते खलु। अदन्तपूर्वपदस्थात् रेफात् परस्य अह्नादेशस्य नाम अह्न इति आदेशः यः कृतः वर्तते, सूत्रे च यः पठितः वर्तते, तस्य यः नकारः तस्य णः स्यात्, तस्य णत्वं भवति इत्यर्थः। अस्तु, एवञ्च अग्रे कथयति
तदन्तविधिनैव सिद्धे अदन्तग्रहणम् अन्तग्रहणं स्पष्टार्थम्। तदन्तविधिना एव तत्र अदन्तात् इति अर्थलाभः भवितुम् अर्हति खलु। भवितुम् अर्हति यदि तर्हि कुतः अन्तग्रहणं कृतम्? अह्नोतः अह्नोतः इत्येव सूत्रं कर्तुं शक्यते खलु इत्यस्य स्पष्टतार्थम् अत्र अन्तग्रहणं कृतं वर्तते। एतादृशस्पष्टतार्थं क्वचित् वचनकरणे च मुनिः स्वतन्त्रः। स्वतन्त्रस्य च मुनेः नियन्तुम् अशक्यत्वात् वयं मुनये नियमं कथयितुं न शक्नुमः, मुनिः अस्माकं कृते नियमं कथयति इति सिद्धान्तः वैयाकरणानाम् अस्ति एव कश्चन प्रसिद्धः भवतु। अग्रे पुनः कञ्चन विचारं कथयति। लक्ष्येषु अहस्सु भवः लक्षाह्णः इत्यत्र णत्वार्थं षादित्यपि बोध्यम् इति। तर्हि प्रयोगः अस्ति लक्ष्येषु अहस्सु भवः लक्षाह्णः। यथा अस्माभिः सर्वाह्णः इति साध्यमानमेव वर्तते, तर्हि लक्षाह्णः इत्यपि प्रयोगः खलु साधनीयः। तर्हि तत्र तु निमित्तः कः? षकारः वर्तते। लक्ष इत्यत्र विद्यमानः ष इति णत्वार्थं षादपि षाद इत्यपि ग्रहणं स्पष्टार्थम्। नाम षात् इत्यस्यापि ग्रहणं कर्तव्यम्। कुतः? रसाभ्याम्नो न समानपदे इत्यत्र। तथा चेत् तर्हि सूत्रार्थः कथं क्रियमाणः अस्ति? अदन्तपूर्वपदस्थात् रेफात् परस्य। तर्हि तत्र रसाभ्याम्नो न समानपदे इत्यतः रेफ एव न ग्राह्यः, ष अपि ग्राह्यः। अतएव लक्षाह्णः इत्यस्य सिद्धिः भविष्यति खलु तदेव अत्र कथयन् अस्ति। लक्ष्येषु अहस्सु भवः लक्षाह्णः इत्यत्र णत्वार्थं षाद् इत्यपि बोध्यम्। तर्हि षाद् इत्यपि बोध्यं यदि तथा तर्हि पूर्वम् एतेनैव खलु उच्यमानं वर्तते। केन? व्याख्यात्रा सूत्रार्थस्य समर्थनं कुर्वता पूर्वमुक्तं खलु रसाभ्याम् णो न समानपदे इत्यतः षकारवर्जम् अनुवर्तते। कथं षकारवर्जं तर्हि अनुवर्तेत? षकारः अपि तत्र ग्राह्यः एव खलु। षकारः अपि गृह्यते यदि तर्हि एव लक्षाह्णः इत्यादिषु तत्र षत्वं भविष्यति। केन? अह्नोदन्तात् इत्यनेन। तथा चेत् सूत्रार्थे अपि तर्हि किञ्चित् परिवर्तनं कर्तव्यं स्यात्। किं वक्तव्यं स्यात्? अदन्तपूर्वपदस्थाभ्यां रेफषकाराभ्यां परस्य अह्नादेशस्य नस्य णः स्यात् न वा? अतएव लक्षाह्णः इति प्रयोगः सेत्स्यति। अत्र पूर्वपदम् अदन्तपूर्वपदमेव अस्ति, लक्ष इत्यस्य अदन्तत्वमेव भवति। अपि च निमित्तं तत्र ष इत्यस्ति। मन्ये शेखरकारस्य कश्चन विचारः अयं भवितुमर्हति, अथवा व्याख्यातुः एव अयं विचारः अस्ति वा इति एकवारं द्रष्टव्यम्। एकक्षणम् अहं शेखरग्रन्थं पश्यामि। शेखरग्रन्थे अस्मिन् विषये किमपि उक्तं वा इति पश्यामः। मातरिषिच्च नैव अग्रे। अमैव
व्ययेन तृतीया न्यन्यतरस्य अन्नोदन्तात् अदन्तपूर्वपदस्थात् रेफात् परस्य अह्नः अह्नोदन्तात् कथयति अतः इत्येव पूर्वपदविशेषणतया समानाधिकरण्येन अन्वयेन अदन्तपूर्वपद इत्यर्थलाभे अन्तग्रहणं स्पष्टार्थम् अस्तु। अह्न इति नान्तानुकरणात् षष्ठी इति द्व्यहन्नेति नैव शेखरे अयं विचारः न कृतः अस्ति। अस्तु, तत्त्वबोधिनीकारेण अस्मिन् विषये किमपि उक्तं वा पश्यामः। जहीन मद्रराज अह्नोन्न एतेभ्यः इत्युक्त्वा सर्वादिभ्येति समासान्ते। अस्तु, अग्रे भाष्ये तु अह्नादेशः रेफादिति उक्तः अस्ति। तत्त्वबोधिन्यां पश्यामः। यदि तु लक्ष्ये अहस्सु भवः इत्यादि व्युत्पत्त्या लाक्षाण्णः इत्यपि प्रयोगः अस्ति तर्हि षादित्यपि बोध्यम्। तर्हि तत्त्वबोधिन्याम् उक्तम् इति कृत्वा तर्हि प्रौढमनोरमायाम् अयं विचारः स्यात् निश्चयेन। रसाभ्याम् इत्यधिकारात् तत्रापि यदिकारः एव स्थापितः। यदि तु लाक्षाण्णः इति अथवा लक्षाण्णः इति अस्ति तर्हि षकारस्यापि अनुवर्तनं स्वीकर्तव्यं। नाम षकारस्य अनुवर्तनं प्रकृते प्रयोगं वीक्ष्यैव, परन्तु प्रयोगः यदि केनापि तथा व्यवहृतः वर्तते, परन्तु प्रयोगः व्यवहर्तुं न शक्यते इत्यपि नास्ति। प्रयोग लक्षाण्णः अथवा लाक्षाण्णः इत्यादि प्रयोगाः यदि व्यवहर्तव्याः तर्हि तु निश्चयेन रसाभ्यां नोनः समानपदे इत्यतः न केवलस्य रेफस्य एव अपि तु षकारस्यापि अनुवर्तनं कर्तव्यम् इति अनुसन्धानपरकः कश्चन विषयः अत्र एतेन चर्चितः। भवतु, उत्तमम्। अस्माकं कृतेपि विचारणाय कश्चन अंशः अत्र लब्धः। इतोपि सूक्ष्मतया सूत्रार्थः बुद्धौ उपविष्टः। भवतु, समीचीनम्। अग्रे गच्छामः। कथयति, प्रत्युदाहरणं विचारयति व्याख्याता। किं कथयति? समासान्ते परे इति किम्? नाम समासान्ते परे एव ऋणत्वं भविष्यति एवं किल? तथा न खलु। समासान्तचर्चा अह्नोदन्तात् इत्यत्र नास्ति खलु। ओहो, इदं प्रत्युदाहरणम् अग्रे यद् उच्यमानमस्ति तद् अह्नोदन्तात् इत्यस्य नास्ति, परन्तु अह्नोह्न एतेभ्यः इत्यत्र उक्तं खलु समासान्ते परे। अतः अस्य प्रत्युदाहरणस्य सम्बन्धम् अह्नोदन्तात् इति णत्वशास्त्रेण सह मावगच्छन्तु, परन्तु अह्नोह्न एतेभ्यः इत्यत्र यदुक्तं किमुक्तम्? अह्नादेशः स्यात् समासान्ते परे। तत्र समासान्ते इत्यस्मिन् विषये चर्च्यते। कथयति किम्? समासान्ते परे इति किम्? द्वे अहनी भृतः जहीनः। अस्माभिः पूर्वं रूपं निर्मितमेव। अन्नष्टखोरेव इत्यत्र ख प्रत्ययस्य उदाहरणत्वेन जहीन इति रूपं साधितमेव। तत्र कथयति अत्र समासान्तविधेः अनित्यत्वात् तजभावे अह्नादेशो न। समासान्तस्य विधेः अनित्यत्वात् प्रकृते अह्नादेशः न भवति इत्यर्थः। अपि च प्रकृते प्रत्ययः यः वर्तते ख प्रत्ययः स च समासान्तप्रत्ययः नास्ति। नाम समासान्तः इत्यस्मिन् अधिकारेण पठितः इति कृत्वा अह्नादेशः तत्र न भवति। तच् तु समासान्तविधेः अनित्यत्वान् न भवति। अस्तु, इदं प्रत्युदाहरणं वस्तुतः अह्नोदन्तात् इति णत्वविधायकशास्त्रात् पूर्वमेव दातुं युज्यते।
न वा भवन्तः चिन्तयन्तु। एषः णत्वस्य अर्धं विषयम् उक्त्वा तस्य उदाहरणम् अग्रे वक्ष्यति, ततः मध्ये तत्र समासान्ताः किं, समासान्ते परे इति किम् इति अन्योन्य एतेभ्यः इत्यस्य प्रत्युदाहरणम् अत्र वदन्नस्ति। यद्यपि इदं प्रत्युदाहरणम् एतेन णत्वविधानात् पूर्वमेव वक्तव्यम्। भवतु व्याख्याता अपि स्वतन्त्रः अस्ति, यथा मुनिः स्वतन्त्रः न किञ्चित् पाठकस्य सम्भ्रमः भवति। यदि तु पाठकः जागरूकः तर्हि तु क्लेशो नास्ति। भवतु, अस्तु, तर्हि इदानीं णत्वे प्रविशामः, णत्वचर्चायां प्रविशामः। उदाहरणमस्ति सर्वाण् इति। प्रकृते कथं विग्रहः? सर्वम् अहः, सर्वं चैतद् अहश्च, सर्वम् अहः इति विग्रहे पूर्वकालैक सर्वजगत्प्राणनवकेवलाः समानाधिकरणेन इत्यनेन सूत्रेण समासः भवति। समासे का स्थितिः जाता? सर्वाहन् इति स्थितिः खलु जाता। तत्र राजाः सखिभ्यश्टच इत्यनेन टच का स्थितिः जाता? सर्वाहन् टच, टचः अ अवशिष्यते। टचि सति ततः अह्नोह्न एतेभ्यः इत्यनेन सर्व अह्न इति आदेशः कृतः। तर्हि का स्थितिः जाता? सर्व अह्न अ, टचः अ तु अवशिष्टः एव अस्ति खलु। अह्नादेशः कृतश्चेदपि टचः अ तु अवशिष्टः एव अस्ति। यतः टचि सति एव तत्र अह्नादेशः भवति, एवं किल। तर्हि तत्र पररूपं कर्तव्यं वा सवर्णदीर्घः कर्तव्यः वा इति मम जिज्ञासा। नैव, तत्र यस्येति च इत्यनेन अकारलोपः भविष्यति। नाम अह्न इति यः आदेशः कृतः वर्तते तस्य यस्येति च इत्यनेन क्लेशो नास्ति। यस्येति च इत्यनेन अकारलोपः। का स्थितिः जाता? सर्व अह्न, अह्न इति अकारान्तः यः आदेशः कृतः आसीत् तस्य यस्येति च इत्यनेन अकारस्य लोपः। टचः यः अ सः आगत्य इदानीं मिलति। सर्व अह्न अ मेलनेन सर्व अह्न सवर्णदीर्घः सर्वाह्न, सर्वाह्न इत्यवस्थायां णत्वेन भाव्यम्। केन? अह्नोदन्तात्। अतः सर्वाह्न इति। रात्रान् हा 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 पुंसि इत्यनेन पुंस्त्वे सर्वाह्नः इति प्रयोगः क्रियते। नाम समग्रं दिनम् इत्यर्थः। एवं किल। एवमेव ते सर्वेपि ये एतच्छब्देन परामृष्टाः ते सर्वेपि अस्माभिः अत्र चिन्तनीयाः वर्तन्ते। तदनन्तरं तत्र प्रथमः शब्दः सर्व, ततः अग्रे कः? एकदेश इति पठितः। तत्र एकदेश इत्यनेन तु अर्थग्रहणं क्रियते। नाम तस्य अह्नः एकदेशः इति पूर्वम् अस्माभिः स्पष्टं कृतमेव। अतः उदाहरणं भवति पूर्वाह्नः इति। अह्नः पूर्वम् इत्यादि विग्रहे सति एकदेशी समासः भवति इति अस्माभिः पूर्वं दृष्टमेव। अतः पूर्वशब्दात् परः अहन् शब्दः यदा भवति तदा तस्य अहन् शब्दस्य स्थाने आदौ अह्नोह्न एतेभ्यः इत्यनेन सूत्रेण अह्न इति अकारान्तः शब्दः। ततः अपि पूर्वं तत्र राजाः सखिभ्यश्टच इत्यनेन टच् कर्तव्यः। यतः टचि सति एव खलु अह्नादेशः भविष्यति। अतः तदेव पूर्वकालैकसर्वजरत् इत्यनेन समासः, अह्नादेशः,
णत्वम् अपि च अहन्न इत्यत्र अकारलोपः पूर्वाह्न इति पूर्वाह्णः रात्रान्हाः पुंसि चैतन्येन पुंस्त्वं पूर्वाह्णः इत्यस्य रूपस्य सिद्धिः भवति। एवमेव संख्याताह्न इति तत्र अग्रिमः भवति सर्वादिषु अग्रिमः भवति। सर्वादिषु नाम अत्र विद्यमानेषु सर्वादिषु सर्वैकदेश संख्यात इत्यादिषु संख्यात इति भवति। तस्य पूर्वं तु संख्यातरात्रः इति उदाहरणं पठितम्। अधुना संख्याताह्नः इति उदाहरणं पठनीयं वर्तते। संख्यातमहरिति विग्रहः नाम संख्यातं चैतत् अहश्च इति विग्रहः कर्तव्यः। अहन् इति शब्दः नपुंसकलिङ्गे भवति इति वयं जानीमः एव। संख्यातम् अहः इति विग्रहः विशेषणं विशेषेण बहुलम् इत्यनेन विशेषणसमासः। संख्याताहन् इति स्थितौ टच् केन राजाः सखिभ्यश्टच् इत्यनेन संख्याताहन् इत्यवस्थायाम् अह्नो न एतेभ्यः इत्यनेन अह्नादेशः। अतः संख्याताह्न यस्य च इति अलोपः संख्याताह्न कथयति निमित्ताभावान्नणत्वं प्रकृतिनिमित्तमेव नास्ति। अदन्तपूर्वपदे न तु रेफः अस्ति न च षकारः अस्ति अतः णत्वं न भवति। णत्वप्रसङ्ग एव नास्ति। अतः संख्याताह्नः इत्येव वक्तव्यम्। रात्राह्नाः पुंसि इत्यनेन पुंस्त्वञ्च भवति। अग्रे कथयति पुण्यपूर्वस्य त्वग्रे वक्ष्यते। अग्रे संख्यात पुण्य पूर्वस्य तु उदाहरणम् अग्रे वदिष्यामः इति। तत्र स्यात् कश्चन विशेषः अतः सद्यः न उच्यते इति तद् अग्रे मनसि स्थापयन्तु। अग्रे कथयिष्यामः इति। अस्तु अग्रे कथयति संख्यापूर्वस्य उदाहरति। तत्र तत्पुरुषस्याङ्गुले संख्याव्ययादेः इति अनुवर्तते खलु। अतः संख्यापूर्वस्यापि उदाहर्तव्यं वर्तते। किम् द्वयोः अह्नोः इत्यादि। द्वयोः अह्नोः भवः। इदानीं रूपं किं साधनीयमस्ति अस्माभिः? द्व्यह्ना इति रूपं साधनीयम् अस्ति। अतः तत्र कथयति द्वयोः अह्नोः इत्यादि इति विग्रहः क्रियते। द्व्यह्न इति स्त्रीलिङ्गे द्व्यह्ना इति साधनीयमस्ति। पुल्लिङ्गे तु द्व्यह्न इति साधनीयमस्ति इत्यर्थः खलु। तर्हि तत्र अस्ति कश्चन प्रक्रियाक्रमः। सः प्रक्रियाक्रमः ज्ञातव्यः वर्तते। किं कथयति? तद्धितार्थे द्विगुः द्वयोः अह्नोः भवः इति विग्रहः। आदौ अत्र तद्धितार्थोत्तरपदसमाहारे च इत्यनेन द्विगुसमासः कर्तव्यः। कः मूलशब्दः लभ्यते? जिहन् यणसन्धिः भवति। जिहन् इति शब्दः लभ्यते। जिहन् इति शब्दात् टच्। जिहन् जिहन् इत्यवस्थायां भवार्थे ठञ् केन तत्र भवः इत्यस्मिन् अर्थे कालाठ्ठञ् मूले उक्तं खलु। कालाठ्ठञ् इत्यनेन ठञ् भवति। तस्य लुक् केन द्विगोर्लुगनपत्ये सः न तिष्ठति एव। अतः तस्य अर्थस्तु तिष्ठति। अतः पुनरपि किम् अवशिष्टं? द्व्यहन् इत्येव अवशिष्टं। द्व्यहन् टच् टच् अपि अस्ति खलु समासान्तः। द्व्यहन् टच् इति आयातम्। ततः अह्नादेशः केन?
अह्नोह्न एतेभ्यः किम् आयातम् द्व्यह्न अकारान्तत्वम् आयातम् द्व्यह्न इत्यवस्थायाम् इति अह्नादेशे सति सुप्रत्ययः आगच्छति द्व्यह्नः इति रूपं सिद्धम् अणत्वस्य तु प्रसङ्गः नास्ति प्रसङ्गादाः स्त्रियाम् तत्र स्त्रीत्वपक्षे अपि रूपं सिद्धं भवति द्व्यह्ना इति अपि च द्व्यह्नप्रियः इति च इत्यपि यद्यपि अह्नोह्न एतेभ्यः इत्यस्य अह्नोदन्तात् इत्यस्य च विषयः समाप्तः एव वर्तते।